वेदो नित्यमधीयतां तदुदितं कर्म स्वनुष्ठीयताम् तेनेशस्य विधीयतामपचितः कामे मतिस्त्यजताम् आपौ गः मेच्छा व्यवसीयतां निज गृहात् पूर्णं विनिर्गम्यता सङ्गत् सत्सु विधीयतां भगवतु भक्तिर्दृढादीयताम् शान्त्यादिष्परिचीयतां दृढतरं कर्मासु सन्त्यज्यताम् सद्विद्वानुपसृप्यतां प्रतिदि ब्रह्मैकाक्षरमर्त्यतां श्रुतिशिरो वाक्यं समाकर्ण्यताम् वाक्यार्थश्च विचार्यतां श्रुतिशिरः पक्षः समाश्रीयताम् दुस्तर्कात्सु विरम्यतां श्रुतिमतस्तर्को अनुसन्दीयताम् ब्रह्मास्मीति विभाव्यतामहरः देहेहमतिज्यता देहे बुध जल्द परतजता शुद्धवादिश्च्यता प्रतिदिन भिक्षौषम गुज्यता स्वाधन्नमच्यता वसत्त प्राप्ते नतुष्यता शीतोष्णिविह्यता न नतु तो वृथा ्यता औदासीन्यस्यतां जनकृपा नैष्ठुर्यमुत्सृज्यताम् एकान्ते सुखमास्यतां परतरे चेतः समाधीयताम् पूर्णात्मा सु जगदिदं तत्पादितं दृश्यताम् प्राकर्म प्रविलाप्यताम् चिति बलान्नप्युत्तरश्लिष्यताम् प्रारब्धम् त्रिह भुज्यतामतपरब्रह्मात्मनास्ति यता श्लोकपञ्चकमिदम् पठेत् मनुष्यः सञ्चिन्तयत्यनुदिनम् स्थिरतामुपेत्य तस्यासु संसृति दवानलतीव्रघोर तापः प्रशान्तिमुपयाति चिति प्रसादात् परमहंस परिव्राजकाचार्य श्रीमच्छङ्कराचार्य विरचितम् साधनावञ्चकम् सम्पूर्णम् पेतो नित्यमधीय